ओम श्री परमात्मने नमः। अथ नारायण हृदयम्। अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गवर्षिः अनुष्टुप् छन्दः। श्री लक्ष्मी नारायणो देवता। ओम बीजं नमः शक्तिः नारायणायेति कीलकम्। श्री लक्ष्मी नारायण प्रीत्यर्थे जपे विनियोगः। ओम नारायणः परं ज्योतिः इति अंगुष्ठाभ्यां नमः। ओम नारायण परं ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायण परो देव इति मध्यमाभ्यां नमः। ओम नारायण परोध्यादेति अनामिकाभ्यां नमः। ओ नारायण परंधामेति कनिष्ठिकाभ्यां नमः। ओ नारायण परो धर्म इति करतलकरपृष्ठाभ्यां नमः। एवं हृदयादीन्यस्य दिग्बन्धः कार्यः। ओम ऐन्द्रियादि दशदिशम्। ओम नमः सुदर्शनाय सहस्राराय खुंफट् बध्नामि नमश्चक्राय स्वाहा इति प्रतिदिशं योज्यम्। अदध्यानम् उद्यदादित्यसङ्काशम् पीतवाससमच्युतम् शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिम्। ओम नमो नारायणायेति जपः। अथ मूलाष्टकम्। ओम नारायण परं ज्योतिः आत्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायण परो देवो दाता नारायणः परः नारायण परो ध्याता नारायण नमोस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोस्तुते। नारायण परो वैद्यो विद्या नारायणः परः विश्वनारायणः साक्षात् नारायण नमोस्तुते। नारायणाद् विधिर्ज्ञातो जातो नारायणात् शिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजः चांद्रं नारायणं महः वह्निर्नारायणः साक्षात् नारायण नमोस्तुते। नारायण उपास्य स्यात् गुरुर्नारायण परः नारायण परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायण सुखं सेव्यो नारायण शुद्धो नारायण नमोस्तुते। इति मूलाष्टकम्। अथ प्रार्थनादशकम्। नारायणस्त्वमेवासि दहराख्ये हृदि स्थितः प्रेरकप्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनम् नानोपासनमार्गाणां भावहृद्भावबोधकः। भावार्थकृद्भावभूतो भावसौख्यप्रदो भव त्वन्माया मोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रादास्ति त्वदन्यं न हि दैवतम् त्वदन्यं न हि जानामि पालकं पुण्यरूपकम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाप्यहं न सृष्टश्चेत् न स्यात्तव दयालुता आमयो नैव सृष्टश्चेत् औषधस्य वृथोदयः
पापसङ्गपरिक्रान्तः पापात्मा पापरूपदृग त्वदन्यकोत्रपापेभ्यः त्रादामे जगदीतले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैवं मूलाष्टकमुदाहृतं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयं स्तोत्रं यदि चेतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा। एतत्सङ्कलितं स्तोत्रं सर्वकर्मफलप्रदं लक्ष्मीहृदयं चैव तथा नारायणात्मकं जपेद्य सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयं स्तोत्रं जपे नारायण पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीकृतं जपेत् पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् सङ्कलितुं ततः लक्ष्मीहृदयं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जपादिकं कुर्यात्। एतत्सङ्कलितं शुभं सर्वान् कामानवाप्नोति आदिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिगे पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं। भूतपैशाचवेदाला न स्थिरास्तत्र सर्वदा लक्ष्मीहृदयं प्रोक्तं विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनात् लोके धन्यो भवति तत्त्वतः इति अधर्वणरहस्योत्तरभागे नारायणहृदयं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु। ओम।